सम्भाषणसन्देशः 2015 मार्च मासः। श्रेष्ठः कः? कथाकारः ज्ञानशेखरः, मधुरै, तमिळ्नाडु। गङ्गातीरे कश्चन पण्डितः वसति स्म। सः शास्त्रज्ञः, अहङ्कारपूर्णः च। एकस्मिन् दिने सः स्नातुं गङ्गां प्रति गच्छन् आसीत्। तदवसरे तस्य पादरक्षायाः पट्टिका छिन्ना अभवत्। अनतिदूरे कश्चन चर्मकारः आसीत्। पण्डितः चर्मकारस्य निकटं गत्वा, भोः, शीघ्रं समीकृत्य देहि इति आज्ञास्वरेण उक्तवान्। चर्मकारः अविलम्बेन एव पादरक्षां समीकृत्य अयच्छत्। पण्डितः पादरक्षां स्वीकृत्य चर्मकारम् उद्दिश्य एकं नाणकं क्षिप्तवान्। तस्य स्वीकारं निराकुर्वन् चर्मकारः तत् पण्डिताय एव प्रत्यर्प्य, स्वामिन्, मह्यम् एतत् नाणकं मास्तु। भवान् यदा गङ्गायां स्नाति तदा एतत् पूगफलं गङ्गामात्रे ददातु इति उक्त्वा एकं पूगफलम् अयच्छत्। पण्डितः पूगफलं स्वीकृत्य गङ्गानद्यां पदं यावत् स्थापितवान् तावता गङ्गामाता प्रत्यक्षीभूय हस्तं प्रसार्य, मम भक्तेन दत्तं पूगफलं देहि इति उक्तवती। पण्डितेन गङ्गामात्रे पूगफलं दत्तं। गङ्गामाता पूगफलं स्वीकृत्य चर्मकाराय दीयताम् इति उक्त्वा एकं स्वर्णकङ्कणं पण्डितस्य हस्ते अस्थापयत्। तत् कङ्कणं प्राप्तवतः पण्डितस्य बुद्धौ दुश्चिन्तनम् उत्पन्नम्। सः अचिन्तयत्, एतत् कङ्कणं स्वीकृत्य चर्मकारः किं वा कुर्यात्? एतत् यदि मम पत्न्याः हस्ते भवेत् तर्हि महती शोभा स्यात्। मम पत्नी च सन्तुष्टा भवेत् इति। ततः सः भार्यायै तत् कङ्कणं प्रादात्। तस्य पत्नी तत् स्वीकृत्य दर्पणस्य पुरतः स्थित्वा मोदितवती। तदवसरे तस्याः मनसि विचारः जातः, बन्धुजनाः कदा क्रीतं, कियत् मूल्यम् इत्यादिकं यदा पृच्छन्ति तदा कष्टं भवेत् इति। अतः सा पतिम् आहूय, भवान् एतत् कङ्कणं विक्रीय धनम् आनयतु, तदेव वरम् इति। सः पण्डितः राजभवनस्य स्वर्णकार्यं कुर्वतः स्वर्णकारस्य हस्ते तत् कङ्कणं दत्त्वा धनं स्वीकृत्य ततः प्रतिगतवान्। स्वर्णकारः तत् कङ्कणं राज्ञे उपायनीकृतवान्। तद्दृष्ट्वा राज्ञी नितरां सन्तुष्टा अभवत्। सा तादृशम् एव अपरम् इष्टवती। राजा पण्डितम् आहूय, एतादृशमेव इतोपि एकं कङ्कणम् आनीय दीयताम्, नो चेत् भवन्तं कारागृहे स्थापयिष्यामि इति। किं कर्तव्यम् इति पण्डितः न ज्ञातवान्। सः अनत्यगत्या पुनः चर्मकारस्य समीपं गत्वा स्वस्थितिं निवेदितवान्। चर्मकारः अपरं पूगफलं दत्तवान्। एतद् गङ्गामात्रे अर्प्यताम्, सा पुनः अन्यत् कङ्कणं दास्यति, तत् स्वीकृत्य राज्ञै दीयताम् इति उक्तवान्। पण्डितः पूगफलं स्वीकृत्य गङ्गामात्रे दत्तवान्। गङ्गामाता अपरं कङ्कणं दत्तवती। पण्डितः तत् कङ्कणं स्वीकृत्य राज्ञे दत्तवान्। दण्डनात् रक्षणं प्राप्तवान् च। ततः सः चर्मकारस्य समीपं गत्वा क्षमां याचितवान्। तदा चर्मकारेण उक्तं, पण्डितश्रेष्ठ, उत्तमव्यवहारेण उत्तमाचारेण वा जनाः आदरपात्रतां प्राप्नुवन्ति, न तु पाण्डित्येन उत्तमकुले जन्मकारणेन वा इति।